శ్రీమాత్రే నమః. మన జీవితాల్లో వచ్చే ప్రతి సమస్యకి పరిష్కార మార్గం లలితా సహస్రనామంలో చెప్పబడింది. మీరు చేయాల్సింది ఆ లలితా సహస్రనామాన్ని వింటూ చేత్తో ఈ మృగముద్రతో కుంకం పట్టుకోవాలి. పట్టుకుని ఒక శ్రీచక్రానికో, ఒక యంత్రానికో, ఒక విగ్రహానికో, ఒక ఫోటోకో అప్పుడప్పుడు వేస్తుంటే చాలు. కుప్పలు కుప్పలు వేయాల్సిన అవసరం లేదు. ఆ వేసేది కూడా ఇలా పట్టుకుని కుంకుమ ఇలా వేసేయడమే. ఇలా గోరుతో తొయ్యడం కానీ, ఇలా ఇలా వెదపడం కానీ ఎట్టి పరిస్థితుల్లో చేయకూడదు. కుంకుమను చేతితో పట్టుకుని అప్పుడప్పుడు భక్తితో ఇలా వేయాలి. ఈ ఆడియో వింటూ చేయాలి. చేసి ఆ కుంకుమను తీసి నుదుట ధరించాలి. అది ప్రసాదం. ఎవరికైతే సమస్య ఉందో 90 రోజులు ప్రతిరోజు ఒకే సమయంలో ఒకే ప్రదేశంలో ఈ పూజ చేస్తే అద్భుతమైన ఫలితాలు లభిస్తాయి. తప్పనిసరిగా చాలామందికి మేము ప్రయత్నించి అద్భుతమైన ఫలితాలు అమ్మవారి దయ వల్ల సాధింపబడ్డాయి. మీ సమస్య ఎటువంటిదైనా సరే అమ్మని నమ్ముకోండి, లలితా సహస్రనామాన్ని నమ్ముకోండి, ఈ ప్రక్రియ సంపుటీకరణ నమ్ముకోండి. దీంట్లో చెప్పినట్లు తూచా తప్పకుండా 90 రోజులు పాటిస్తే అద్భుతమైన ఫలితాలు సాధించవచ్చు. శ్రీమాత్రే నమః. అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా శ్రీమాతా శ్రీమహారాజ్ఞి శ్రీమత్సింహాసనేశ్వరీ. అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా చిదగ్నికుండ సంభూతా దేవకార్య సముద్యతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా ఉద్యద్భానుసహస్రాభా చతుర్బాహు సమన్వితా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా రాగస్వరూప పాషాఢ్యా క్రోధాకారాంకుశోజ్వలా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా మనోరూపేక్షు కోదండ పంచతన్మాత్ర సాయకా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా నిజారుణ ప్రభాపూరమజ్జద్బ్రహ్మాండమండలా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా చంపకాశోక పున్నాగ సౌగంధికలతక్కచ అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా కురువిందమణి శ్రేణీ కనత్కోటీరమండితా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అష్టమీ చంద్ర విభ్రాజదళికస్థలశోభితా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా ముఖచంద్రకళంకాభా మృగనాభివిశేషకా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా వదనస్మర మాంగళ్య గృహతోరణచిల్లికా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా వక్త్రలక్ష్మీ పరివాహ చలన్మీనాభలోచన అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా నవచంపక పుష్పాభా నాసాదండ విరాజితా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా తారాకాంతి తిరస్కారి నాసాభరణభాసురా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా అశ్వారూఢాధిష్ఠితా సకోటికోటిభిరావృతా. कदम्बमञ्जरी क्लुप्तः कर्णपूरमनोहरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ताटङ्कयुगलीभूततपनोडुपमण्डला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। पद्मरागशिरादत्स परिभाविकपोलभूः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कर्पूरवीटिकामोदः समाकर्षद्दिगन्तरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निजसल्लापमाधुर्य विनिर्भत्सितकच्छपी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मन्दस्मितप्रभापूरमज्जत्कामे समानसा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अनाकलितसादृश्या चुबुकश्रीविराजिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कामे सबद्धमाङ्गल्यसूत्रशोभितकन्धरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कनकाङ्गदकेयूरकमनीयभुजान्विता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कामेश्वर प्रेमरत्नमणिप्रतिपणस्तनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नाभ्यालवालरोमाळिलताफलकुचद्वयी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। लक्षरोमलताधारता समुन्नेय मध्यमा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। स्तनभारदळन्मध्या पट्टबन्धवळित्रया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अरुणारुणकौसुम्भवस्त्रभास्त्वत्कटितटी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। रत्नकिङ्किनिकारम्य रसनादामभूषिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कामे सज्ञातसौभाग्यमार्दवोरुद्वयान्विता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। माणिक्यमकुटाकार जानुद्वयविराजिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। इन्द्रगोपपरीक्षिप्तस्मरत्। तूणा भजङ्गिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। गूढगुल्फा कुर्मपृष्ठजगिष्ठप्रपदान्विता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नखदीधिति सञ्चन्न नमज्जनतमो गुणा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। पदद्वयप्रभाजालपराकृतसरोरुहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। वराणी मन्दगमना महालावण्यसेवतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महापद्माटवी संस्था कदम्बवनवासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सुधासागरमध्यस्था कामाक्षी कामदायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। देवर्षिगणसङ्घातस्तूयमानात्मवैभवा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सम्पत्करी समारूढः सिन्धुरव्रजसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चक्रराजरथारूढः सर्वायुधपरिष्कृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। गेयचक्ररथारूढमन्त्रिणी परिसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। किरिचक्ररथारूढा दण्डनाथा पुरस्कृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ज्वालामालिनिकाक्षिप्तवह्निप्राकारमध्यगा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मन्त्रिण्यम्बा विरचितविशङ्गवधतोषिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विशुक्रप्राणहरणवाराही वीरनन्दिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कामेश्वरमुखालोककल्पितश्रीगणेश्वरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महागणेशनिर्भिन्न विघ्नयन्त्रप्रहर्षिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कराङ्गुलिनखोत्पन्न नारायणदशाकृतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महापाशुपतास्त्राग्निनिग्धग्धासुरसैनिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कामेश्वरास्त्रनिग्धग्धः अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। हरनेत्राग्निसन्धग्धः कामसञ्जीवनौषधिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कण्ठादकटिपर्यन्तमध्यकूटस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शक्तिकूटैकतापन्नकच्यतो भागधारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कुलामृतैकरसिका कुलसङ्केतपालिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अकुला समयान्तस्था समयाचारतत्परा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सहस्राराम्भुजारूढा सुधासाराभिवर्षिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। तटिल्लता समर्षि षट्चक्रोपरिसंस्थिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भवानी भावना गम्या भवारण्यकुठारिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भद्रप्रिया भद्रमूर्ति भक्तसौभाग्यदायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भक्तिप्रिया भक्तिगम्या भक्तिवस्या भयापहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शाम्भवी शारदाराध्या सर्वाणी शर्मदायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शातोदरी शान्तिमती निराधारा निरञ्जना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निर्लेपा निर्मला नित्या निराकारा निराकुला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नित्यमुक्ता निर्विकारा निप्रपञ्चा निराश्रया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नीरागारागमदनी निर्मदा मदनासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निस्संशया संशयज्ञी निर्भवा भवनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निर्नासा मृत्युमदनी निष्क्रिया निष्परिग्रहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निस्तुला नीलचिकुरा निरपाया निरत्यया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दुष्टदूरा दुराचार शमनी दोषवर्जिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महारूपा महापूज्या महापातकनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महामाया महासत्त्वा महाशक्तिर्महारतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महाभोगा महेश्वर्या महावीर्या महाबला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महातन्त्रा महामन्त्रा महायन्त्रा महासना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महायागक्रमाराध्या महाभैरवपूजिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। महेश्वर महाकल्प महाताण्डवसाक्षिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महाकामे स महिषी महात्रिपुरसुन्दरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चतुष्षष्टि उपचाराढ्या चतुष्षष्टिकलामयी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महाचतुष्षष्टिकोटियोगिनी गणसेविता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चराचर जगन्नाथा चक्रराजनिकेतना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पार्वती पद्मनयना पद्मरागसमप्रभा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भानुमण्डलमध्यस्था भैरवी भगमालिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पद्मासना भगवती पद्मनाभसहोदरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। आब्रह्मिकीटजननी वर्णाश्रमविधायिनी। अश्वारूढाधिष्ठिता। ललिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। श्रुतिसीमन्तसिन्धूरी कृतपादाब्जधूलिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। नारायणी नादरूपा नामरूपा विविदिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवज्जिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। रञ्जनी रमणीरस्या रणत्किङ्किरिमेखला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। रमा राकेन्द्रवदना रतिरूपा रतिप्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। काम्या कामकलारूपा कदम्बकुसुमप्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कल्याणी जगती कन्या करुणारससागरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कलावती कलालापा कान्ता कादम्बरी प्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। वरदा वामनयना वारुणी मदविह्वला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विश्वाधिका वेदवेद्या विन्ध्यातननिवासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विधात्री वेदजननी विष्णुमाया विलासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विजया विमला वन्द्या वन्दारजनवत्सला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भक्तिमत्कल्पलतिका पशुपाशविमोचनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। संवृता शेषपाषण्डा सदाचारप्रवर्तिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। तापत्रयाग्निसन्तप्तः समाह्लादरचन्द्रिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। तरुणी तापसाराध्या तनुमध्या तमोपहा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। स्वात्मानन्दलवीभूत ब्रह्माद्यानन्दसन्ततिः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। परा प्रत्यक्तिरूपा पश्यन्ती परदेवता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मध्यमा वैखरीरूपा भक्तमानसहंसिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। शृङ्गाररससम्पूर्णा जयाजानन्दरस्थिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। वोढ्यानपीठनिलया बिन्दुमण्डलवासिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवज्जिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मूलप्रकृति अव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महाकामेशनयन कुमुदाह्लादकौमुदी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भक्तहार्दतमो भेद भानुमद्गुणोज्ज्वला। यावद्भानुसन्ततिः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अप्रमेया सुप्रकाशा मनोवाचामगोचरा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चिच्छक्तिचेतनारूपा जडशक्तिजडात्मिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। निस्सीममहिमा नित्ययौवनामदशालिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मदघूर्णितरक्ताक्षी मदपाटलगण्डभू। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कुलकुण्डालया कौलमार्गतत्परसेविता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिधृतिः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मालिनी हंसिनी माता मलयाचलवासिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सुमुखी नलिनी शुभ्रू शोभना सुरनायिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। वज्रेश्वरी वामदेवी वयोवस्था विवज्जिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। खट्वाङ्गादिप्रहरण वदनैकसमन्विता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अमृतादिमहाशक्तिः संवृता डाकिनीश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अनाहताब्जनलया श्यामा भावदनद्वया। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। दंष्ट्रोज्ज्वला अक्षमालादिधरा रुधिरसंस्थिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मणिपूराब्जनिलया वदनत्रय संयुता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। रक्तवर्णा मांसनिष्ठा गुणान्न प्रीतमानसा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। स्वाधिष्ठानां भुजगता चतुर्वक्त्रमनोहरा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। शूलाध्यायुध सम्पन्ना पीतवर्णा अतिगर्विता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मेधोनिष्ठा मधुप्रीता वन्दिन्यादिसमन्विता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अङ्कुशादिप्रहरण वरदादिनिषेविता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता समर्थकोटिकोटिभिरावृता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पुलोमजाक्षिता बन्धमोचनी बन्धुरालका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। विवशरूपिणी विद्या वेदाजगत्प्रसूः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। ताम्बूलपूर्तमुखी दाडिमी कुसुमप्रभा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मृगाक्षी मोहिनी मुख्या मृणानी मित्ररूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। नित्यतृप्ता भक्तनिधिर्नियन्त्रे निखिलेश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पराशक्ति परानिष्ठा प्रज्ञानघनरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। माध्वीपानालसामत्ता मातृकावर्णरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महाकैलासनिलया मृणालमधुदोर्लता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। अश्वारूढाधिष्ठिता। स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कटाक्षकिङ्करी भूतकमलाकोटिसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कलात्मिका कलानाथा काव्यालापविनोदिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सचामररमावाणी सव्यदक्षिणसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्ति त्रिदृशेश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। त्र्यक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ध्यानगम्या परिच्छेद्या ध्यानदा ज्ञानविग्रहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्ववेदान्त संवेद्या सत्यानन्दस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। लोपामुद्राच्युता लीला क्षुब्धब्रह्माण्डमण्डला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवज्जिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। योगिनी योगदा योग्या योगानन्दायुगन्धरा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वाधारा सुप्रतिष्ठा सतसद्रूपधारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। एकाकिनी भूमरूपा निर्द्वैताद्वैतवज्जिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अन्नदावसदा वृद्धा ब्रह्मात्यैक्यस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। भाषारूपा बृहत्सेना भावा भावविविद्यिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सुखाराध्या शुभकरी शोभना सुलभागतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। राजराजेश्वरी राज्यदाहिनी राज्यवल्लभा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। राजत्कृपा राजपीठ निवेशित निजाश्रिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलीश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। स्वतन्त्रा सर्वतन्त्रेसी दक्षिणामूर्तिरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भवदा वसुधा वृष्टिः पापारण्यदवानला। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। रोगपर्वतदम्भोणि मृत्युदारुकुठारिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। महेश्वरी महाकाली महाग्रासा महासना। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अपर्णा चण्डिका चण्डमुण्डा चरणिशूदिनी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। क्षरक्षरात्मिका सर्वलोकेशी विश्वधारिणी। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। त्रिवर्गधात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। दुराराध्या दुरादर्शा पाटली कुसुमप्रिया। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटि। कोटिकोटिभिरावृता। महती मेरुनिलया मन्दारकुसुमप्रिया अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। वीराराध्या विराड्रूपा विरजा विस्ततोमुखी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। प्रत्यग्रूपा पराकासा प्रणदा प्राणरूपिणी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मार्ताण्डभैरवाराध्या मन्त्रिणीन्यस्य राज्यदू अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सत्यज्ञानानन्दरूपा सामरस्य परायणा अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कपर्दिनी कलामाला कामधुक्कामरूपिणी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। कलानिधिः काविकला रसज्ञा रससेवितिः अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। परञ्ज्योतिः परन्धाम परमाणुत्परात्परा अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्जिता अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। प्राणीश्वरी प्रणदात्री पञ्चाशत्पीठरूपिणी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता। जन्म मृत्युजरा तप्त भक्तजनविश्रान्तिदायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सर्वोपनिषदुत्कृष्टा शान्त्यतीतकलात्मिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कल्पनारहिता काष्ठा कान्ता कान्ताद्धविग्रहा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। संसारपङ्कनिर्मग्नसमुद्धरणपण्डिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। धर्माधारा धनाध्यक्षा धनधान्यविवृद्धिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। वीरगोष्ठिप्रिया वीरा नैष्कम्यानादरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विज्ञानकलना कल्या विदग्धा बैन्दवासना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। तत्त्वाधिका तत्त्वमयी तत्त्वमद्धस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। स्वस्ति। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सदोदिता सदा तुष्टा तरुणादित्यपाटला। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। कौलिनी केवलानर्घ्य कैवल्यपददायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। मनस्विनी मानवती महेशी मङ्गलाकृतिः। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। विश्वमाता जगद्धात्री विशालाक्षी विरागिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। प्रगल्भा परमोदारा परामोदा मनोमयी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। पञ्चयज्ञप्रिया पञ्चप्रेतपञ्चादिशायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। शाश्वती शाश्वतैश्वर्या सर्वदा सर्वमोहिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। लोकातीता गुणातीता सर्वातीता शमात्मिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। सुवासिन्यच्छन प्रीता शोभना शुद्धमानसा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। योनिमुद्रा त्रिकण्डेसी त्रिगुणाम्बा त्रिकोणगा। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अनघा अद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अभ्यासातिशयज्ञाता षडद्वातीतरूपिणी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। आबालकोपविदिता सर्वानुल्लङ्घ्य शासना। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता।